ओम नमो भगवते दशराजा अथात पंचांगर्षाणां ओंकारमंत संयुक्तम नित्यं ध्यायन्ति योगिनः कापदं मोक्षदं तस्मै ओंकाराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वरा नमस्ते पितभारुंधनकाराय नमो नमः। ओं नमो भगवते रुद्राजा ओं भूद्भुवस्वः ओं नम नमस्ते ऋत्रभण्डवकुतोदैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दैः शिवतमा शिवम् बभूवते सदुः शिवाश भव्यायातपदजानोरुत्तमृदय ओम् अम् कं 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 घं कं अम् ओम् ओम् नमो भगवते रुद्राजा नम ओम् पूर्वांगरुद्राय नमः। महादेव महात्मानो महापातकनाशनम् महापापकरं वन्दे मकाराय नमो नमः। ओम् भूद्भुवस्वः ओं निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सामस्यसो यस्य सर्वलिङ्गग्रस्तापयति पाणिमन्त्रम् पवित्रम् ॐ इं चं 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 ईं ॐ नमो भगवते रुद्राजा मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवम् शान्तम् जगन्नाथम् लोकानुग्रहकारणम् शिवमेकम् परम् वन्दे शिकाराय नमो नमः। ॐ भूद्भुवस्वः ॐ शिम् अपयतभृत्युरपसन्न आगनवैवस्वतो नो अभयम् कृणोतु पन्नम् वनस्पतेरिभाभिरश्रीयतानो रजिस्तजतान्न शचीपतिः। ॐ कुम् तन्धन् दन्धन्नम् ॐ ॐ ॐ नमो भगवते रुद्राजा शिम् ॐ पश्चिमाङ्गरुद्राय नमः। वाहनम् वृषभोजस्य वासुकि दन्तभूषणम् वामीशिक्तिधरम् वन्दे वकाराय नमो नमः। ॐ भूद्भुवस्वः ॐ क्वाम् प्राणान् ग्रन्थिरुद्रामाविशान्तकः एनान्येनाभ्याहस्व नमारुद्राय विष्णवे वृत्तिर्मे पाहि। ॐ ऐं तं सं तं धन्तम् ऐं ॐ ॐ नमो भगवते रुद्राजा वाम् ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितम् देवम् सर्वम् व्यापिनमीश्वरम् किल्लिङ्गम् पूजयेन् नित्यम् यकाराय नमो नमः। ॐ भूद्भुवस्वः ॐ यम् य रुद्र अक्नुज अप्तुज ओषधीषिज रुद्रो विष्टा भुवनाभिमेध तस्मै रुद्राय नमो अस्तु। ॐ ॐ पं फं पं फं मम् ॐ ॐ नमो भगवते रुद्राजा
यम ओम ऊर्ध्वांगरुद्राय नमः। ॐ नम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्निसदिप्रदीप्तकनकप्रस्पर्धितेजोमयम् गम्भीरसलिलामवेदजनकम् सम्राजनम् सुन्दरम् अर्थेन्दुत्यतिलोलपिङ्गलजटाभार प्रपद्योरगम् वन्दे सिद्धसुरासुरेन्द्रणमिदम् पूर्वमुखम् शूरिणा। ॐ नमो भगवते रुद्राय नम ॐ पूर्वाङ्गर्चाय नमः। अघोरेभ्योरघोरेभ्यो घोरघोररेभ्यः सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु। रुद्ररूपेभ्यः कालाप्रभ्रमरञ्जनद्युजनिभम् जागृत्तपिङ्गेक्षणम् कर्णोद्भोदितभोगिमत्सरमणिप्रोकीर्णदुमुष्प्राङ्कुरम् सर्पप्रोतकपालशुक्तिशकलभुजागिन्न सच्चेकरम् वन्दे दक्षिणमीश्वरस्य कुटिलभ्रुभङ्ग प्रौद्रम् मुखम्। ॐ नमो भगवते रुद्राय नम ॐ दक्षिणमुखाय नमः। ॐ शिम् सत्योजातम् प्रपद्यामि सत्योजाताय वै नमो नमः। भवे भवे नाति भवे भवत्तमाम् भवाद्भवाय नमः। कालेयाचलमिन्दुकुण्डकमलम् गोक्षीरवेगप्रभम् भस्माभ्यक्रमनङ्गदेहदहनज्वलावलीलोचनम् ब्रह्मीन्द्रादिभवत्कलैस्त्रिपदैरभ्यर्चितम् योगिभिः वन्देहम् सकलम् कलङ्करहितम् स्थानोऽनुगम् पश्चिमम्। ॐ नमो भगवते रुद्राय पश्चिममुखाय नमः। ॐ त्वाम् आमदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोबलाय नमः। गौरम् कुङ्कुमपङ्किलम् सुतिलकम् जापाण्डुगन्धस्थलम् भूविक्षेपकटाक्षवीक्षणलसत्त्वम् सत्यकर्णोत्फलम् स्निग्धम् ब्रह्मफलाधरप्रकटितम् नीलालकालङ्कृतम् वन्दे पूर्णशशाङ्कमण्डलयुगम् वक्रमुखरस्योत्तरम्। ॐ नमो भगवते रुद्राय वाम् ॐ उत्तरमुखाय नमः। ॐ यम् ईशानसर्वविद्याधानीस्तरत्सर्वभूतानाम् ब्रह्माधिपदब्रह्मणाधिपदब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्तावुचक्तगुणेतरम् परतरम् शत्रम् सतत्त्वात्मकम् तस्मादुत्तमतत्त्वमक्षरविदम् चेदम् सदा योगिभिः। ओङ्कारादिसमस्तमन्त्रजनकम् सूक्ष्मादिसूक्ष्मम् परम् शान्तम् पञ्चममीस्तरस्तपदनम् खम् व्यापितेजोमयम्। ॐ नमो भगवते रुद्राय यम् ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणी पातु शङ्करः पश्चिमे पातु विश्वेशः नीलकण्ठस्तथोत्तरे ईशान्यान् पातु मे सर्वः आग्नेय्यान् पार्वतीपतिः नैऋत्याम् पातु मे रुद्रो वायव्याम् नीलोहितः। ऊर्ध्वे त्रिलोचनः पातु अथरायाम् महेश्वरः
एताभ्योदश दिग्भ्यस्तु सर्वतत्पादु शंकरा नादुतो रुद्रमर्चये ज्ञातपूर्वकं जपहो मार्जना हृदय कविजिव्याख्या शिवा तन्मोदा पापकाशिनी गजान सर्वासं तमजा गिरीशंताशी शिखाजी नम अस्मन्महत्यर्नवेन्दरिक्षे भवा अधि एषां सहस्रयोजने पथं वाधितं वसी शिरसि नम सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां ఏషాస్త్రజోజనే వధం పాదితన్వసి లలాటాయ నమః అగుంసస్సు దిశత్వసురంతరిక్షసర్థోతాపే దిశదతిభ్యుర్జురో నసదు దృషద్వ నసదు నసద్యో వసదత్యా గోజా అభజా అధ్రిజా అసంబృహదు భ్రువార్మధ్యాయ నమః ల్యంబకం విడామేదు గంధిం పుష్యవర్ధనం ీయమాభ్యా నమస్కృత్యాయ జపస్యాయ చ నమస్కార్యాయ చ నీవ్యాయ చ నమస్తోత్యాయ చ సరస్యాయ చ నమోధాత్యాయ చ వైషంతాయ చ కర్ణాభ్యా నమః మానస్తోకేతర జీమాన ఆయుషిమానో కోషమానో అశ్వేషు రీరిషా వీరాన్మానోరుద్రమాతోధీర్హ విశ్వంతో నమసా విధేమదే నాశికాయై నమ అవసత్యతమస్తకం సహస్రాక్షసతే సుధే నిశీర్య శక్యానా ముఖా శివానస్తువనాభవ ముఖాయ నమ నీలగ్రీవాస్తికంఠాస్తర్వా అధ క్షమాచరా ఏషాం సహస్రయోజనే వధం వాదితమసీ కంఠాయ నమః నీలగ్రీవాస్తికంఠాశివకంహృత్తా ఉపస్థితా ఏషాం సహస్రయోజనే వధం వాదితమసీ ఉపకంఠాయ నమః నమస్తే అస్తాయుధా జానాతరాజ ధృష్ణవే ఉభాభ్యాపుటే నమో బాహుభ్యాంతపథంపనే బాహుభ్యా నమః యాతే హేతన్మే దృష్టమహస్తే బభోవదే ధనుః తయాస్మాన్ విశ్వరస్తమయక్ష్మజా పరిభుజా ఉపబాహుభ్యా నమః యే తీర్థాది ప్రచరంతి శుకావంతారి శక్తినః ఏషాం సహస్రయోజనే వధం వాదితమసి హస్తాభ్యాం నమః సత్యో జాతం ప్రపద్యామి సత్యో జాతాయ వై నమో నమః భవే భవే నాది భవే భవ స్వహాం భవస్వాయ నమః అంగుష్ఠాభ్యాం నమః భావదేవాయ నమః జ్యేష్ఠాయ నమస్తేష్ఠాయ నమారుద్రాయ నమః కాళాయ నమః కర వికరణాయ నమో బల వికరణాయ నమో బలాయ నమో బల ప్రవసనాయ నమః సర్వభూతమనాయ నమో మనోన్మనాయ నమః తజ్జనీభ్యా నమః అఘోరేభ్యో రఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యః సర్వశర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్య మధ్యమాభ్యా నమః సత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నారుద్ర ప్రచోదయాత్ అనామికాభ్యా నమః ఈశాన సర్వవిద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి బ్రహ్మ శివో మే అస్తు సదాశివో.
कनिष्ठिकाभ्यासम् नमाभक्तिदिकेभ्यो देवानामृदेभ्यो नम विक्षीणकेभ्यो नम विजृम्भक्तेभ्यो नम आनर्हतेभ्यो नम आमीभक्तेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमः पृष्ठाय नमः नमस्तक्षत्यार्धकारेभ्यश्च भो नमो नमः तुलारेभ्यः कर्मारेभ्यश्च भो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवे देधान्ये दिशां च पदये नमो नमा वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः पार्श्वाभ्यां नमः विद्यर्धनश्च पत्निनो विशल्यो बाणवारूता अनेशम् हस्त्येशव आहुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भस्तमपत्सदाग्रे भूतस्य जातस्वतिरेक आसीत् सदाधारपृथिवीम् व्याभुगे माम् कस्मै देवाय हविषा विधेम नाभ्यै नमः नीधुस्तमशिवतमशिवानस्वमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आदर विनाकम् बिभ्रदागहि तस्यै नमः ये भूतानामधिपतया विशिखा सक्तपर्तिनः येषारूढास्त्रयोजने वधम् बाधितम् अपि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु विमतो जनान् येषारूसहस्रयोजने वधम् बाधितमसि अण्डाभ्यां नमः सथिराजातवेदाः अक्षरम् परमम् पदम् वेदानाकम् शिर उत्तमम् शतवेदसे शिरसि माता ब्रह्मभूतृभस्तुभूम् अपानाय नमः मानो महान्तमुतमानो अर्थकम् मान उक्षन्तमुतमान उक्षितम् मानावधी पितरम् मातमातरम् प्रिया मानस्तनुवरुद्रवीरिषा ऊरुभ्यां नमः एषते वृत्तभागश्चन्दुषस्वतेना वसेन परोमूज वतोतीत्यवततधन्वा विनागहस्य कृत्तिवासाः जानुभ्यां नमः सगुणश्चरित्वामपाबाहुशत्रूर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीधारथेन रक्षोहा विप्राणु अपपाधमानः जङ्घाभ्यां नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वाक्येश रुद्रस्तस्मै रुद्राय नमो अस्तु दुर्भाभ्यां नमः ये पथाम् पथिरक्षय ऐलभृदा यौदुधः एषागुम् सहस्रजाजने वधम् बाधितन्मसि पादाभ्यां नमः अध्यवाचदधिभक्ता प्रथमादैव्याभिषक् अहेरुस्य सर्वाम् भजन्तु सर्वास्तयातु भान्तः कवचाय नमः नमाभिर्विने जगभजिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीधुषे
अथो ये अस्य सत्त्वानो हन्ते श्लोकं नमः तृतीयनेत्राय नमः प्रपञ्चसम्पदस्तमुभजोताग्वो मम अस्त्राय भज य एतावम् तस्य भूरागुंसस्य दिशाहृत्राविदस्थिते एषागुंसहस्रजाजने वधम् वादितमसि इति दिग्बन्धः ॐ नमः भगवते रुद्रायति नमस्कारम् नसेत् ॐ मार्ध्ये नमः नम्नाधिकायै नमः मङ्गलाय नमः भम्मुखाय नमः गङ्कण्ठाय नमः गंहृदयाय नमः ईं दक्षिणहस्ताय नमः ृङ्गामहस्ताय नमः प्राङ्गाभ्यै नमः यं पादाभ्यां नमः सत्योढातं प्रपद्यामि सत्योढाता यवै नमो नमः भवे भवे नाति भवे भव समान् भवाद्भवाय नमः आराभ्यां नमः आमदेवाय नमस्येष्ठाय नमस्तेष्ठाय नमाधृत्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनात्मनाय नमः ऊरुमध्यमाभ्यां नमः सर्वशर्वेभ्यो नमस्ते अस्तु हृद्गरूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नारद्रः प्रचोदयात् मुखाय नमः ईशानस्सर्वविद्यानामीश्वरस्सर्वभूतानाम् ब्रह्मारिपदर्ब्रह्मणारिपदर्ब्रह्मा शिवो मे अस्तु सदा शिवोर्ध्वे नमः महामङ्गलपङ्करिष्टे अस्य श्री हंसगायत्री महामङ्गस्य आत्मा ऋषिः परमा आत्मा देवता अव्यक्तगायत्री छन्दः हं बीजम् सः शक्तिः सोऽहं कीलकम् हंस महामङ्गजपे विनियोगः हंसां मङ्गुष्ठाभ्यां नमः हंसीं तर्जरीभ्यां नमः हंसों मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखारी वसतु हंसैं कवचाय हुं हंसों नेत्रत्रयाय वौषतु हंसः अस्त्राय फट् ऊर्ध्ववस्तुवनोऽपि दिग्बन्धः ध्यानम् गमागमस्थम् करणादिशून्यौ शिशूपदीपम् तिमिरापहारम् पश्यामि ते सर्वजनान्तरर्थम् नमामि हंसम् परमात्मरूपम् देहो देवालयः प्रोक्तः जीवो देवस्तनादनः यदेदज्ञाननिर्माल्यम्
सोहं भावेन पूजयेत्। हंसहंसः परमहंसस्तोऽहं हंसस्तोऽहं हंसः। हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। यथादिभ्यंसगायत्री जपेत्। हंसहंसे यो ब्रूयाद्धंसो नाम सदाशिवः। एवं जगति विधिकृत्वा ततस्तम्पुटमारभेत्। जिन्नमस्कारः इन्द्रादीन् दिक्षुर्निजस्य। ॐ ॐ नम भूर्भुवस्वः। ॐ ॐ त्राता रवीन्द्रमविता रवीन्द्रगुं हवे हवे गुहपंशु रवीन्द्रम् कुबेरुचक्रम् गुरुहूतमिन्द्रग्रस्वस्तिना भगवाधार्तिन्द्रः। ॐ नमो भगवते रुद्राय। ॐ ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवस्वः। ॐ नम् तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वजासुषीष्ठा करिष्ठवह्निदमश्चोषुडानो विश्वात्तेषाकुंसि प्रमुमुभ्यस्मदु। ॐ नमो भगवते रुद्राय। नम्पोम् आग्नेय ऋग्भागे अग्नये नमः। ॐ भूर्भुवस्वः। ॐ सुगन्धः पन्थामभजम् कृणातु यस्मिन् नक्षत्रे यम एति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवा तदस्य चित्रम् हविषाजि राम। ॐ नमो भगवते रुद्राय। ॐ ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्वः। ॐ भम् असम्बन्धमयजमानमिच्छस्तेनस्येत्यान्तस्करस्यान्वेषी अन्यमत्परिच्छसार इत्या नमो देवि निरुते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय। सम्पाम् निरृतदिग्भागे निरृतये नमः। ॐ भूर्भुवस्वः। ॐ गम् सत्त्वायाविब्रह्मणा वन्दमा दत्तदाशास्ते यजमानो हविद्भिः हभेदमानो वरुणेह बोद्धुर्षम् समान आयुप्रमोषी। ॐ नमो भगवते रुद्राय। गम्पाम् पश्चिमदिग्भागे वरुणाय नमः। ॐ भूर्भुवस्वः। ॐ त्वम् आराधयद्भिः शिखिनीभिरध्वरम् सहस्रिणीभिरुपयायि यज्ञम् वायो अस्मिनु हविहिमालयस्त यूयम् पाकस्वत्तिभिस्तदारः। ॐ नमो भगवते रुद्राय। पम्पाम् वायुव्यदिग्भागे वायवे नमः। ॐ भूर्भुवस्वः। ॐ केम् वयंसावभ्रतेतवा मनस्तनोषि बिभ्रतः प्रजापन्तो अधीमहि इन्द्रादीदेवी सुभगा सुपत्नी। ॐ नमो भगवते रुद्राय। केम् उत्तरदिग्भागे कुबेराय नमः। ॐ भूर्भुवस्वः। ॐ ॐ कमीशाहर्जगतस्तस्थुषत्परिम् धियद्यन्त्रमवदे होमहे भयम् पूषानो यथा वेदसा तसकृधे रक्षिता वायुरदग्धस्वस्तये। ॐ नमो भगवते रुद्राय। पृङ्काम् ईशान्यदिग्भागे ईशानाय नमः। ॐ भूर्भुवस्वः। ॐ ताम् अस्मैर्चाभ्यना पर्वता सौवृद्धार्थे फलभूतो सजोषाः यस्यंसते सुभते धाय पक्ष इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। ॐ नमो भगवते रुद्राय। दाम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः। ॐ भूर्भुवस्वः। ॐ यम् योनापथि विभवा दक्षदा निवेशनी यच्छा नश्चर्म सत्प्रथा। ॐ नमो भगवते रुद्राय। यम् ॐ
अथो ऋग्भागे पृथिव्यै नमः। ततः दशांतर उद्दीकरणम् ॐ भूर्भुवस्तुवः ॐ नमस्यं भवेदमयो भवेद नमस्यङ्कराय तमयस्तराय च नमश्शिवाय च शिवतराय च प्रातारमिन्द्रमपितारविन्द्रगुंहवे हवे सुहभगुं शूरमिन्द्रम् भुवेदुशक्तम् गुरुभूतविन्दग्रस्वस्तिनो भगवाधात्विन्दः नमस्यम् भवेदमजो भवेद नमस्यङ्कराय तमयस्तराय च नमश्शिवाय च शिवतराय च ॐ ॐ ललाटस्थाने पूर्वदिग्भागे पशुपतये नमः। ॐ भूर्भुवस्वः ॐ नमस्यम् भवेदमजो भवेद नमस्यङ्कराय तमयस्तराय च नमस्तिभाज शिवतराय च वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेणोपजासतिष्ठा यदिच्छावन्धनमश्चाशुगानो विश्वात्मेधाकोशिप्रमुभ्यस्पदु नमस्यं भवेदमयो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च नम् ॐ आग्नेयदिग्भागे अग्नये नमः। नम् ॐ आग्नेयदिग्भागे प्रस्थाने पार्वतीपतये नमः। ॐ भूर्भुवस्तुवः ॐ ॐ नमस्यं भवेदमयो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च सुगन्धः पन्थापभयम् कृणातु यस्मिन्नक्षत्रे यम एति राजा यस्मिन्नेनमभ्यजन्तमुतदेपा तदस्य रित्रगम् हविषाय जाम नमस्यम् भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च ॐ ॐ दक्षिणदिग्भागे कर्णस्थाने शङ्कराय नमः। ॐ भूर्भुवस्तुवः ॐ भं नमस्यं भवेदमजो भवेद नमस्यङ्कराय च मयस्कराय च नमस्तिभाज शिवतराय च असुम्बन्धमजदवानमिच्छस्येतस्येकेत्यान्तस्करस्यान्तेति अन्नमस्परिच्छसा इत्या नमो देवनिरतेतुभ्यमस्तु। नमस्यं भवेदमजो भवेद नमस्यङ्कराय च मयस्कराय च नमस्तिभाज शिवतराय च ॐ निरुदृदिग्भागे सुखस्थाने रुद्राय नमः। ॐ भूर्भुवस्तुवः ॐ गं नमस्यं भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च तत्त्वाराभिब्रह्मणा वन्दमाधत्वदासास्ते यजमानो हविद्भिः अहेडमानो वरुणेह भोगोद्युरुजगु समान आयुप्रमोषीः नमस्यं भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च गं ॐ पश्चिमदिग्भागे बाहुस्थाने विश्वेशाय नमः। ॐ भूर्भुवस्तुवः ॐ वं नमस्यं भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च आरा निजिद्भिश्चितिरेवरद्धरकूसहस्रणेभिरुपजाहिज्ञम् वायो अग्निन हविषिमादयस्वजूयम् पादस्वस्तिभिस्तदानः नमस्यं भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च वायव्यदिग्भागे नासिकास्थाने नीललोहिताय नमः। ॐ भूर्भुवस्तुवः ॐ तेन् नमस्यं भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमस्तिभाज शिवतराय च मयकूसामन्त्रकेतवः मनस्तरोषि बिभ्रदः व्यापन्तो असीमहि इन्द्राणी देवी सुभगा सुमत्री नमस्यं भवेदमजो भवेद नमस्यङ्कराय तमयस्कराय च नमः शिवाय च शिवतराय च
उत्तर दिग्भागे चतुर्थाने नीलकंठाय नमः। ओम भूर्भुवस्तुनः ओम क्रुं नमस्तंभवे नमोभवे नमस्तंकराय नमस्कराय नमस्तिभाय शिवसराय च अमीशाजकुषस्परी धियमदेहोमे वय ऊषा नो यथा मेधसा मधत्वे रक्षिता वायुदब्धत्वस्तये नमः शंभवे नमजो भवे नमश्चंकराय नमजस्तराय नमस्तिभाय शिवसराय च भृंकोम ईशान्यदिग्भागे नाभिस्थाने सर्वेशाय नमः। ओम भूर्भुवस्तुवः ओम त्रं नमस्तंभवे नमोभवे नमस्तंकराय नमस्तराय नमस्तिभाय शिवसराय च अस्ते रुद्राभ्यना पर्वता सौमृत्ताहत्ये भरन्तु सजोषा यस्य उसतेऽस्तु भवेदानि पत्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। नमस्तंभवे नमोभवे नमस्तंकराय नमस्तराय च नमस्तिभाय च शिवसराय च लाक्कां ओर्ध्वरिग्भागे मूर्ध्निस्थाने त्रिलोचनाय नमः। ओम भूर्भुवस्तुवः ओम यम नमस्तंभवे नमोभवे नमस्तंकराय नमस्तराय च नमस्तिभाय च शिवसराय च योना पृथिवी भवा वृक्षरा दिवेशनी यक्षानश्चर्म सप्रथा नमश्शंभवे नमोभवे नमश्शंकराय नमस्कराय च नमस्तिभाय च शिवसराय च यम्पोम अगादिग्भागे पादस्थाने महेश्वराय नमः। षोडशांकर उद्रीकरण प्रारंभ। ओम भूर्भुवस्तुवः ओम कं त्रिभुवनसि प्रपाहणोरोत्रेतानीकेन पाहि मामाहिपुंसि। ओम नमो भगवते रुद्राजा अं शिखास्थाने रुद्राय नमः। ओम भूर्भुवस्तुवः ओम कं मंदिरशिवाहनोत्रेतानीकेन पाहि मामाग्नि विबृहि मामाधिकंसि। ओम नमो भगवते रुद्राजा आं ओं शिरस्थाने रुद्राय नमः। ओं भूर्भुवस्तुवः ओं इं स्वात्मोऽधिप्रदेशातोत्रेतानीकेन पाहि मामाग्नि विबृहि मामाधिकंसि। ओम नमो भगवते रुद्राजा इं ओं मूर्ध्निष्ठाने रुद्राय नमः। ओम भूर्भुवस्तुवः ओम ईं सुषोरि विश्ववेदारोत्रेणानीकेन पाहि मामाग्नि विबृहि मामाधिकंसि। ओम नमो भगवते रुद्राजा ईं ओं ललाटस्थाने रुद्राय नमः। ओम भूर्भुवस्तुवः ओम कुं कुशिकशिखवीरोत्रेणानीकेन पाहि मामाग्नि विबृहि मामाधिकंसि। ओम नमो भगवते रुद्राजा ओम नेत्रस्थाने रुद्राय नमः। ओम नेत्रस्थाने रुद्राय नमः। ओम भूर्भुवस्तुवः ओम ओम अंधाररथिबम्भादी रौद्रेणानीकेन पाहि मामाग्नि विबृहि मामाधिकंसि। ओम नमो भगवते रुद्राजा ॐ ॐ कर्णस्थाने रुद्राय नमः। ॐ भूर्भुवस्तुवः ॐ क्रुं अवश्रुधिरुवत्स्वान्त्रोद्रेणानीकेन पाहि मामाग्नि विभिः मामाधिकंसि।
ओं नमो भगवते रुद्राय ॐ मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ ॐ सिन्धुर्शिवाद्यादिरोगोत्त्रेतानीकेन पाहि माग्नेर्ब्रह्मामाहिगुंसीः ॐ नमः भगवते रुद्राय ॐ ॐ कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ क्लुं सम्राटसिद्धानोगोत्त्रेतानीकेन पाहि माग्ने ॐ नमो भगवते रुद्राय ॐ ॐ बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ क्लुं परिहृत्यो हिमवमानोरोद्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमो भगवते रुद्राय ॐ ॐ हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः पृथक्वाभिनभत्वान्त्रोद्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमो भगवते रुद्राय ॐ ॐ नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ ऐं असंवृष्टोऽसि हव्यसूदोरौद्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमो भगवते रुद्राय ऐं ॐ कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ ॐ अर्धधापाशुभद्योतीतोत्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमः भगवते रुद्राय ॐ ॐ ऊरुत्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ ॐ ब्रह्मज्योतिर्शिशुवद्धामा रौद्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमः भगवते रुद्राय ॐ ॐ जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ अं अजोऽप्येकभास्तोद्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमः भगवते रुद्राय ॐ ॐ जङ्घस्थाने रुद्राय नमः ॐ भूर्भुवस्तुवः ॐ अः अहिरधिभुक्षिशोरोद्रेणानीकेन पाहि माग्ने विबृहि मामाधिगुंसि ॐ नमः भगवते रुद्राय अः ॐ पादस्थाने रुद्राय नमः स्वगतिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेश्वराधिको भवति सर्वभूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्ष यमभूतशाकिनी दागिनी सर्पश्वापरतस्करज्वराद्युपद्र उपघाताः सर्वे स्वलन्तमुपश्यन्तु माम् रक्षन्तु ममासपरिवारम् रक्षन्तु सर्वजीवाः रक्षन्तु ततः आत्मरक्षा कर्तव्याः ॐ मनोज्योतिर्दृहकापाद्यम् विच्छिन्नम् यज्ञमूसभिमम् दधातुम् बृहस्पतित्तनुताभिमह्नो विश्वे देवा यहमादयन्ताम् गुह्याय नमः अपो यज्ञस्तभिधाजनानाम् प्रतिहेतुमिवा यदि मुषासम् यक्त्वा इव प्रभया वृत्तिहा नाप्रभातमस्विष्णते नागमच्छा नाभ्यै नमः अग्निर्मोर्ध्वादिनः कविपतिप्रसृजा अयम् अपामूरे नागुरुदिनुवदी हृदयाय नमः ओ
मूर्धान दिवो अरतिम पृथिव्यावै साधनसारजालभग्निम् कविगुंखं राजवरिशङ्करानामासन्नापात्रम् जनयन्त देवा कण्ठाय नमः मर्माणि ते पन्नभिश्चादिना विशालस्थानादामृदेनाभिवस्ता पुरारुवरीढो परिभक्ते अस्तु नयम् सन्तामनमनन्तु देवा मुखाय नमः दातवेधा यदि बाबा भगोषी ईश्वानरो यदि बाबैत्युतोषी शं प्रजाभ्यो यजमानाय लोकम् ऊर्जम् पुष्यन्तरदभ्यापवृत्वा शिरसे नमः ब्रह्मा मन्तदसृजता तदकामयता समात्मना पद्येजेति आत्मन्नात्मन्नित्यामन्त्रयत तस्मै दशमगुंहूतः प्रत्यशृणात् स दशभूतो भवतु दशभूतो भवैनामैषः तं वा एतं दशभूतपुंसन्तम् दशभूतेत्यादिक्षते परोक्षेण परोक्षप्रिया इव हि देवा आत्मन्नात्मन्नित्यामन्त्रयत तस्मै सप्तमगुंहूतः प्रत्यशृणोतु स्वसप्तभूतो भवतु सप्तभूतो हवैनामैषः तं वा एतनू सप्तभूतनू सन्तम् सप्तभूतेत्यारक्षते परोक्षेण परोक्षप्रियादि वै देवा आत्मन्नात्मन्नित्यामन्त्रयत तस्मै षष्टगुंहूतः प्रत्यशृणोतु षड्भूतो भवतु षड्भूतो हवैनामैषः तं वा एतं षड्भूतं सन्तम् षड्भूतेत्याचक्षरे परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्त्रयत तस्मै पञ्चमगुंहूतः प्रत्यशृणोतु स पञ्चभूतो भवतु पञ्चभूतो हवैनामैषः तं वा एतं पञ्चभूतपुंसन्तम् पञ्चभूतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्थगुंहूतः प्रत्यशृणोतु स चतुर्भूतो भवतु चतुर्भूतो हवैनामैषः तं वा एतं चतुर्भूतपुंसन्तम् चतुर्भूतेत्यारक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तमब्रवीदु त्वं वै मे नेदिष्ठगुंहूतः प्रत्यश्रंशीः वयैनाख्यातार इति तस्मान्गुहैनाश्चतुर्होतार इत्यादिक्षते तस्माच्छुषपुत्राणागुंहृद्यतमः नेदिष्ठहृद्यतमः नेदिष्ठ ब्रह्मणः भवति य एवं वेद इत्यात्मरक्षा कर्तव्याः ततः शिवसङ्कल्पम् प्रारम्भः येनेकम् भूतम् भुवनम् भविष्यत्पदगृहीतमृतेन सर्वम् येन यज्ञस्याजते सप्तहोता तन्मे मनस्तिवसङ्कल्पमस्तु येन कर्माणि प्रचनम् विधीरा यतो वाचा मनसा चारुषन्ति यत्संमितम् मनस्तञ्चरम् विप्रादिनस्तम् मे मनस्तिवसङ्कल्पमस्तु येन कर्माण्यपसोपनीषिणो यज्ञे शृण्वन्ति विरथे सुधीराः यन पूर्वम् यक्षवन्तम् प्रजानान्तम् मे मनस्तिवसङ्कल्पमस्तु यत्प्रज्ञानमुदते तोषुभिश्चज्योतिरन्तरमुदम् प्रजासु यस्मान्न अर्थे किञ्च न कर्म क्रियते तन्मे मनस्तिवसङ्कल्पमस्तु सुषारधिरश्चानि वयम् मनुष्यान्मे क्रियते पशुभिर्वाचिनी वा
स्विष्टम जरजघम चिष्ठम मे मनस्व संकल्पमस्त यस्मृतस्ता भजजोमूषिस्तूतिष्ठाधना विभारा यस्मृत सत्मत प्रजा ते मनस्व संकल्पमस्त यदत्तम दशपञ्चत्रिंशकम् चत्वरम् तन्मेतनस्य सङ्कल्पवस्तु ॐ यज्जाग्रतो दूरमपैति सर्वम् तत्सप्तस्य तथैवेति दूरङ्गमम् ज्योतिषाम् ज्योतिरेकम् तन्मेतनस्य सङ्कल्पवस्तु येनेकम् विश्वम् जगतो बभूवदे देवापि महतो जातवेदा ते देवाग्निस्तद्वाविस्तत्सौर्यस्य मनस्व सङ्कल्पमस्तु ये नत्यो पृथिवीशान्तरिक्षन्ति ते पर्वता प्रतिज्योतिषश्च ते नेतुम् जगत्याप्तम् प्रजानान्तम् मे मनस्व सङ्कल्पमस्तु ये मनोहृदयञ्जेति देवायेति पिता आपोहेतुर्यरस्तिः येष्टोत्रेतृषीभङ्करम् सन्तम् हे मनस्व सङ्कल्पमस्तु अचिन्त्यम् च प्रमेयम् च व्यक्ताव्यक्तपरम् च यत् सूक्ष्मात् सूक्ष्मतरम् ज्ञेयम् तन्मे मनस्व सङ्कल्पमस्तु एकादशशतम् च सहस्रम् चायुतम् च द्वियुतम् च प्रयुतम् च पुरम् च पूरम् च समुद्रस्य बद्धर्जान्तस्य पदार्थस्य तन्मे मनस्व सङ्कल्पमस्तु एपञ्च पञ्चादशशतम् सहस्रमयसंयत्पुदम् च एकक्षिश्चेश्च काष्टाकञ्चीहम् तन्मे मनस्व सङ्कल्पमस्तु वेदाखमेकम् पुरुषम् महान्तमादित्तबन्धन्तमः परस्तात् यस्य जोहिम् परिपश्यन्ति धीराः तन्मे मनस्व सङ्कल्पमस्तु यस्यैकम् धीराः पुरन्ति अवयो ब्रह्माणमेकम् तावृतमिन्दुम् सापरम् शङ्कमञ्जोराकाशम् तन्मे मनस्व सङ्कल्पमस्तु परात्परदरम् ब्रह्मतत्परात्परतो हरि यत्परात्परतोऽधीशम् तन्मे मनस्व सङ्कल्पमस्तु परात्परदरम् जीव तत्परात्जीव यत्परम् यत्परात्परतोऽधीशम् तन्मे मनस्व सङ्कल्पमस्तु यो वेदायुषुराशक्तिः सर्वव्यापी महेश्वरी अत्यदुस्तानाथर्वैस्तन्मे मनस्व सङ्कल्पमस्तु यो वै देवम् महादेवम् प्रणवम् पुरुषोत्तमम् यः सर्वे सर्ववेदाश्चतन्मे मनस्व सङ्कल्पमस्तु प्रयतः प्रणवोऽङ्कारम् प्रणवम् पुरुषोत्तमम् ओङ्कारम् परमात्मानम् तन्मे मनस्व सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु वक्ष्यतेश्च धर्मीश्वरः अकालो निर्गुणोऽप्यात्मा तन्मे मनस्व सङ्कल्पमस्तु गोभिर्तिस्कन्धनेन चायुषा जबलेन च प्रतिजातिभिपुष्कताक्षम् तन्मे मनस्व सङ्कल्पमस्तु ॐ त्र्यम्बकम् विरामहे सुगन्धिम् पुष्टिवर्धनम् पूर्वाकमिपबन्धनान् भक्तामुक्षीयमावृतात् तन्मे मनस्व सङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतात्तमोदम् तन्मे मनस्व सङ्कल्पमस्तु कैलासशिखरावासा हिमवत्तिकन्यया नीलकण्ठम् प्रणीतम् च तन्मे मनस्व सङ्कल्पमस्तु विश्वतस्य क्षुरुतविश्वतो विश्वतो हस्तवत विश्वतः स्वात् संबाहुभ्यामन्तमरिसंवदत्रैकीत्या वा पृथिवी जनयम् देवलेकस्तम्भे मनस्व सङ्कल्पमस्तु चतुरो वेदादधीत सर्वशास्त्रमयम् विदुः इतिहासपुराणानाम् तन्मे मनस्व सङ्कल्पमस्तु मानो महान्तपदमानो अध्वरम् मानवृक्षमतपदमानवृक्षितम् मानवी पितरङ्गोतमातरम् पुजामानस्तर्वोरुद्रीर्षस्तम्भे मनस्व सङ्कल्पमस्तु
ृतम सत्यं परं ब्रह्म पुरुषं कृष्ण पिंगलं ओर्धरेण विरूपाक्षं विश्वरूपाय वे नमो नमस्तन्मे मनस्य वसंकल्पमस्तु तद्रुद्राय प्रतिगदते ईषुत्तमाय भव्यसे भोजे वसन्तकं हृदि तद्वाक्येन हृदयस्तस्मै हृत्ता धर्मोपस्तुतं मे मनस्य वसंकल्पमस्तु ब्रह्मजिज्ञानं प्रथमं पुरस्तात् त्रिषे मदस्त्रजो भेदाव तमुत्मजापमाकस्य मिथ्यास्तदस्तजोरि मथनस्य विवस्तं मे मनस्य वसंकल्पमस्तु यः प्राणतो निमिषतो महित्वैकनिद्राजा जगतो भूपा य ईदे अस्य त्रिपदस्य त्रिपदः कस्मै देवाय हविषाभिदे भवन् मे मनस्य वसंकल्पमस्तु आत्मना फलरा यस्य विश्व उपासने प्रशिषम् यस्य देवा यस्य छाया पृथम् यस्य मृत्युः कस्मै देवाय हविषाभिदे भवन् मे मनस्य वसंकल्पमस्तु योऽर्द्रो अक्षूरो अप्सय ओषधीषयोऽर्द्रो विश्वाभवनाभिदेश स्मै हृता धर्मो अस्तुतम् मे मनस्य वसंकल्पमस्तु अन्धद्वाराङ्गुराधरुषान् नित्यपुष्टाङ्गरीषिणी ईश्वरीम् सर्वभूतानाम् तामिवपक्षये स्थियन्तम् मे मनस्य वसंकल्पमस्तु नमकै चमकै देवपुरुषसूक्तञ्जयद्विरुः महादेवञ्चरत्तुल्यम् तम् मे मनस्य वसंकल्पमस्तु य इदम् शिवसङ्कल्पम् सदाध्यायन्ति ब्राह्मणाः केवलम् मोक्षम् गमिष्यन्ति तम् मे मनस्य वसंकल्पमस्तु ओम् नमो भगवते सज स्वसङ्कल्पमो हृदयाय नमः सहस्रशीरुषा पुरुषा सहस्राक्षसहस्रपात् सभूतम् विश्वतो भक्त्वा अत्यधिक्षद्दशाङ्गुलम् पुरुष एवेदम् सर्वम् यद्भूतम् नित्यभव्यम् उदापसत्त्वस्येशानः यदन्येनातिबोधति एतावारश्च महिमा अतोज्यानादुष्टपूरुषः पारोऽस्य विश्वा भूतानि त्रिपादस्यापृतम् दिवि त्रिपादोत्थम् धैपुरुषः पादोस्येहाभवा पुनः ततो विश्वम् यत्रावधु आशनाशने अभि तस्मात् विराटजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात्थो विमतो पुरः यत्पुरुषेण हविषा देवाधिक्यमसंगत वसन्तो अत्याशीराज्यम् श्रीष्मतिष्ठश्च रद्धरिः सप्तास्यासम् परिधयः विश्वत्थरिधक्रदाः देवायुष्यच्यन्तम् वाताः अबद्धम् पुरुषम् पशुम् तैयक्तम् बलिधिक्रोक्षम् पुरुषम् जातमक्षतः तेन देवा अजगन्त आध्यार्षयस्ते तस्माद्यज्ञात्सहुदः संहृतम् पुरुषराज्यम् पशुवृत्तावृत्यक्रेवादित्यात् आर्ण्याञ्चाज्ञास्ते तस्माज्ञात्सहुदः अधस्तावानिजग्निरे छन्दाकुंशिजग्निरे तस्मात् चतुस्तस्मादराजत तस्मादश्चा अदायन्त एकेतो भजारतः धावो हरिक्रिरे तस्मात् तस्माद्धाता अधावदः चत्पुरुषम् चरुः हरिहाव्यकल्पयन् भङ्कमत्यको बाहू पाभूरूपादावृत्येते ब्राह्मणाश्च भगवादीः बाहूराधन्यकृतः पूर्वोदकस्य पद्रांशूतो अराजत चन्द्रमामनसो जातः चक्षोस्तूर्जो अराजत महानुङ्गश्चाणात्वायुरजायत नाभ्या आसीदन्तरिक्षम् ईष्णाद्यौस्तमवर्तत पद्भ्याम् भूभिस्तुशस्त्रोत्रात् तथा लोकाम् अकल्पयन् वेदाः वेदम् पुरुषम् महान्तम् आदित्यवर्णम् तपसत्तु भावे सर्वाणि रूपाणि विचित्य धीरः
नामानि कृत्वा विवदन् जरास्ते धाता पुरस्ताद्यमुदादहारा चक्रः प्रविद्वान् प्रतिशतसहस्रः तमेकम् विद्वान् अमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन हिक्यमैनम् सुधेमाः तानि धर्माणि प्रथमान्तासम् ये हनाकम् महिमानः सजन्ते यत्र पूर्वे साक्षात् सन्ति देवाः ओम् नमो भगवते रुद्राय पुरुषसूक्तकर्मशिरसे स्वाहा सम्बोध पृथिवीरसाच्च विश्वकर्मणः समवर्ततादि तच्चक्रश्चा विदधत्रूपमेति तत्पुरुषस्य विश्वकाजातमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तादु तमेकम् वित्तानमृतयः भवति धान्यः पन्था विद्यते जनाय प्रजापतिश्चरधिगर्भे अन्तः अजायमानो बहुधा विराजते सत्यधीरा परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधनः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वोचो देवेभ्यो जातः नमो ऋचार ब्राह्मये ऋचम् ब्राह्मणि जनजन्तः देवा अग्रेतरब्रुवन् यत्रैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे ग्रीष्यते तक्ष्णीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्त्रौचात्तम् इष्टम् मनुषाण अमुम् मनुषाण सर्वम् मनुषाण ओम् नमो भगवते रुद्राजा उत्तरनारायणमूषिकारी वषद् ओम् आशिष्टिशानो वृषभो न जिघ्नोघराधनः शोभनस्य ऋषणीनाम् सङ्क्रन्दनानि मिह एकवेदश्रुतकोशेनादयत्ताकम् सः सङ्क्रन्दनेनानि विशेषयुष्टुनादित्तादेन दुष्यभनेन धृष्णाः तदिन्द्रेण देशतत्सहस्रम् युधो तदयुहस्तेन पुष्टाः स इजुहस्तैश्चिभृत्मसीरग्रस्पृष्टा स युध इन्द्रो गणेन संहृष्टदित्सोमपापाहुशर्षूर्ध्वनम् वा तदिहिलाभिरस्ता बृहस्पते परिदीजानधेन रक्षोहा विद्यानु अपवादमानः प्रपञ्चम् तेना प्रवृणायुधायजम् नस्माकमेध्य वितारथानाम् ओत्रविदम् गोविदम् वज्रबाहुञ्जयम् तमस्म प्रवृणम् तमोजसा यमकुंसजात अनुवीरयुद्धमिन्द्रकुंसखाजोधु तनूरभद्भम् बलविज्ञाजः सविरप्रवीतस्वाहस्वान् वाजी सहमान उग्रः अभिवीरो अभिधत्तारहोजारीत्तमिन्द्र प्रथमातिष्ठगोविदु अभिगोत्राणि सह साकाहमानो जायो वीरः शतमन्धुरिन्द्रः दुष्यवनकृतराषाढहिध्योऽस्माकम् तेना अवतु प्रजित्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः एव सेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्रग्रे इन्द्रस्य कृष्णावर्णस्य राज्ञ आदित्यानाम् मरुदाहम् शब्द उग्रम् महामनसाम् भुवनस्य वानाम् घोषो देवानाम् जयतामुदस्थात् अस्माकमिन्द्रस्करुतेषध्वजेष्वस्माकम् या इषवस्ता जयन्तु अस्माकम् वीरा उत्तरे भवन्तस्मारुदेवा अवताहवेषु उद्धरुषयनकभर्णायुधान्यत्सप्तनामकानाम् महागुंसि उद्धृत्रानुवादिनाम् वादिनाञ्चाधाम् जयतामे विघोषः कुभक्ते तरेतानरस्यापस्तन्तु बाहवः इन्द्रावश्चर्म यक्षत्सनाधृष्ट्या यथा तथा कपसृष्ट्या परापदशरभ्ये ब्रह्मसंसिता पृच्छामित्रान् प्रविषवैषान् कञ्चनाच्युजः मर्माणि ते वर्णभिच्छादया विषावस्ता राजावृते नाभिवस्ता पुरोर्वरीयो वरिवत्ते अस्तुजयम् सन्तावनमरन्तु देपाः यत्तमानाः सम्पतन्ति मानापि शिखादिव इन्द्राधत्तत्तवृत्रः विश्वाः शर्म यच्छतु
असुरा प्रतिशं तद प्रतिरधत्ता प्रतिरधत्तम यद प्रतिरधम गिरीजो सांपा प्रत्येपतेन इदमानो भ्रातृजान्विहत्यतो अनभिजितमेवाभिधेति दिशत्वम् भवति दिशाक्षराभिराभिराजेभूलोकौ लोकजोत्सृत्यासोदशाक्षरा विराणन्नम् विराज्येपान्नाद्ये प्रतिरिक्षत्यसदि पपा अन्तरिक्षमन्तरिक्षमिवाग्नीभ्रमाग्नीभ्रे ॐ नमो भगवते रुद्राजा आशिष्यशानो प्रतिरथङ्कपजाजहुम् प्रतिबूढमेककपालाग्निर्मभत्येकमतिरिक्षम् चावन्तो वृत्त्यास्पस्तेभ्यः कमकरम् पशूनागम् शर्माधि शर्म इदमानस्य शर्म मे यच्चैक एव ऋत्वो न तृतीयाजतश्च आकृत्ये ऋत्रपशुस्तञ्जुषत्रैषते ऋत्रभागस्ताहस्वस्याम्बिकया सञ्जुषत्तमेषदङ्गमेष्टाजपुरुषाजभेषजमसो अस्तम्भ्यम् वेषजनु सुभेषजम् यथा सति सुरम् मेषाजमेष्ट्या अवाम्ब रुद्रमतिमक्कमरेमद्यम्भकम् यथा नष्टेत सक्करस्यथा नोपस्तु सक्करस्यथा नः पशुपसक्करस्यथा नो व्यवसायजयाद्यम्भकम् विदामहे सुगन्धम् पुष्टवर्धनम् पूर्वारकमबन्धनान् भृत्यात्मक्षीयमावृतादु एष ते ऋत्यभागश्चन्द्रहस्त तेनाभेन परो मुदपतो देह्यवतसम्भा विनाशहस्तश्चत्युवासाः प्रतिपूर्षमेककपालान्निर्वपति जाता एव प्रजार्द्रान् निरवदयते एककपाला भवन्ति एकथैव ऋत्रम् निरवदयते नाभिहारयति निरभिहारयेतु अन्तरवचानिनगोरुत्रम् कुर्यात् एकोल्मुखेन हन्ति तद्धिरुत्रस्य भागभेयम् इमाम् निषञ्जन्ति एषा वीरुत्रस्य दिशु वाजामेव दिशुरुत्रम् निरवदयते रुद्रो वा अपशुकाया आहुत्यैनातिष्ठत असौ ते पशुर्दिनिर्दिशेत्तम् विश्यात् यमेव द्वेष्टि तमस्मै पशम् निर्दिशति यदिनद्विश्यात् आहृत्ये पशरजब्रूयात् न ग्राम्यान् पशूर्धिनत्ति नारण्यान् चतुष्पथेषु भवति एष वा अग्नीनाम् अग्नीशो नाम अग्निवत्येव जुभोति मध्यमेन वर्णेन जुभोति सृभ्येषा अधो खलु अन्तमेन इव होतव्यम् अन्तर एव रुद्रम् निरपदयते एष ते रुद्रभागस्तः पुष्टाम्बिकजेत्याः शरद्वा अस्याम्बिकास्तसा तया वा एष हिरस्ति जनु हिरस्ति सैवैरनु साधमयति भेषजक्रम इत्याह यावन्त एव प्रशवः एभ्यो भेषजम् करोति अवाम्बरुद्रमनिबहीत्याह आदिशमेवैतामाशास्ते जम्बकम् विदामः इत्याह वृत्तात्मक्षीयमामृतादिपावैतदाः उच्चिरन्ति भगत्यरीप्सन्ति मूते कृत्वासजन्ति यथा जनङ्घ्यते वसम् करोति सादृगेव ददु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमाजन्ति अपः परिषिञ्चति रुद्रस्यान्तरिहित्यै प्रवा एतेऽस्माल्लोकाश्च वन्दे ये जम्बकैश्चरन्ति आदित्यम् तनुम् पुढरेत्य निर्भवति इयम् वा अरिदिः अत्यामेव प्रतिष्ठन्ति व्यभ्राद्बृहत्तमर्थोज्ञम् मध्वायत्रिक्कपदापरुसम्पातजूतो यो अभिरक्षदुत्पनाः प्रजाः पुपोषबहुधा विरा आरति विभ्रात्बृहत्यपरिधोज्ञम् मध्वायत्रिक्कपदापरुसम्पातजूतो यो अभिरक्षदुत्पनाः प्रजाः पुपोष बहुधा विरा आरति ॐ नमो भगवते राजा प्रतिपूर्षम् प्रतिपूर्षम् विभ्रादिने तत्त्वयाय भूषतु त्वमग्ने रुद्र असुरो महोदिवस्तकंसद्धोमारुदम् वृक्ष ईशिषे संवाते हृदयेत्यादिसङ्गयः सम्पूषा वृतपाशरुत्तनाः पापो राजानमद्धरित्रमोहोतारकंसत्यजकूरोदस्योः अग्निम् पुरातनयुत्नो रचित्ताध्यर्णरुपमोदे गुणध्वम् अग्निरोहोताधराजीयानुपस्थे मातुस्त्रभावुलोके युवाकविस्पुरदिष्टरामाधत्तारुस्तीनावलवद्ध इच्छा साध्येव कण्डेव वीदिन्नो अद्यधिक्कस्य जिह्वामविदामगुह्याम् स आयुरागाप्सुरभिर्वदानो भद्रावकत्येव भूतिन्नो अद्य अक्रन्दरग्निः समयम् निमज्जौः क्षावाले लिहद्वीरुहस्तमन्त्यम् सज्जोरिज्ञानो विहीमिद्धो अक्षरारोरसी भारुणाभाद्यन्तः
सूरीपुरमणि गहोदोषास्तोरेक्षा आमे प्रतिष्ठापना सौभगारे पावके तुभ्यंता अंगिस्तमिश्चास्तु अग्ने कामायेदिरे अस्यामतम् काममग्नेतवोऽस्त्यस्यामनयोरेव सुवीरम् अस्यामवाजमभिवाजयन्तोऽस्यामध्युम्नमजरन्ति श्रेष्ठम् च विश्वमारताग्ने जुमन्तमाभरा वसापुरस्त्रामूढयिम् सश्चिदानस्तन्नतूरोचनस्था अजरे भिन्नारदध्वज्यविष्ठः यः पावकः पुरुदमः पुरूणि पृथूर्यज्ञरुजातिपर्वम् आदिष्टे विश्वतो दधदयमग्निरुवरेण्यः पुनस्ते प्राण आदिपराजस्तुवाते आजत्ताग्नेहमिषोरिषाणो घृत प्रदीक घृतजो निरेधि घृतम् पीत्वा मृषादितव्यम् पितेव पुत्रमभिरक्षता दिवम् तस्मै ते प्रतिहर्यते जातवेदोपितर्षणे अग्नेजना विधुष्टुतिम् दिवः परिप्रथमज्ञे अग्निरस्तद्विवीजम् परिजातवेदा प्रतीयमप्तु द्रमणा अजस्रन्धान एनम् जनते स्वाधीः शुचिपालकमजोग्ने बृहद्विरोचते सङ्घृतेऽभिराहुतः विशानो रक्तमृजाक्यो दुर्मरुषमादिश्रियेरुजानः आकिरमतो अपवत्तजोभिर्जरे हन्त्योरुदर्यसुरेधाः कायदिशेरुपरिन्ते जहानक्षुकिरे दोरभीके अग्निश्चमनवत्यञ्जुमानक्षुत्थाधिजञ्जनयत्स्फूटयच्च स तेजीरसामर्थात्तोरपुरधिक्षस्वत्यस्तु भिक्षूः अग्ने राजोरसमस्य प्रभूतो भूरामदेशः स्मृतयस्य वस्तः अग्ने सहन्तमाभरच्छुन्नस्य प्रासहारयिम् विश्वालिश्चरुषणीरभ्यासावादिर्षुन्तासः समग्ने पृतनासहङ्गोऽभिक्षाप्तहाभरात्मूनिधत्यो दातावादस्य कोपदा उक्षान्नाजभिषान्नाजरामपृष्ठाय एधते स्तोमीर्विधे माग्नये पद्मायतो नो अस्यत्रसद्वाचक्रे अक्षत्यरुषात्मान्नम् सत्सन्नपूर्णोच्चन्धारादेवरेरवकेष्येष्टन्तः अग्रहार्योमूढिपवधातुकोऽजभिषञ्चनः आरेवादत्वदुक्षुणाम् अग्नेपवस्तस्तवा अस्मेवत्यस्तुवीर्यम् दधत्कोषमूढयिम् मयि अग्ने पापकदोषा मन्त्रजादेवजक्पया आदेपान्वक्ष्यक्षिजा तनः पापकदीदिपोऽग्ने देपाभिहावः उपशक्यगो हविश्चन अग्निस्तुतौ व्रततमस्तु द्रविप्रस्तुभिकविः शुचीरोहुदा पुरग्नेहृदयस्तव शुक्रानन्दीरते समच्चो देविश्चत्रजः समग्ने रुद्रो अधरो महोरिवः समुदग्धमारुदम् वृक्षगीरिषे संवापेरुणैरीयादिसङ्गयः त्वम् पूषापिषतः पाथिनुत्मा देवा देवेषु त्रयध्वम् प्रथमा द्वितीयेषु त्रयध्वम् तृतीयास्तृतीयेषु त्रयध्वम् तृतीयास्तचतुर्थेषु स्वयध्वम् चतुर्थाः पञ्चमेषु स्वयध्वम् पञ्चमा षष्ठेषु स्वयध्वम् षष्ठा सप्तमेषु स्वयध्वम् सप्तमा अष्टमेषु स्वयध्वम् अष्टमा नवमेषु स्वयध्वम् नवमा दशमेषु स्वयध्वम् दशमा एकादशेषु स्वयध्वम् एकादशा द्वादशेषु स्वयध्वम् द्वादशा त्रयोदशेषु स्वयध्वम् त्रयोदशा चतुर्दशेषु स्वयध्वम् चतुर्दशा पञ्चदशेषु स्वयध्वम् पञ्चदशा षोडशेषु स्वयध्वम् षोडशा सप्तदशेषु स्वयध्वम् सप्तदशा अष्टादशेषु स्वयध्वम् अष्टादशा एकान्न विपुंसेषु स्वयध्वम् एकान्न विपुंसा विपुंसेषु स्वयध्वम् विपुंसा एकविपुंसेषु स्वयध्वम् एकविपुंसा द्वाविपुंसेषु स्वयध्वम् द्वाविपुंसास्त्वयो विपुंसेषु स्वयध्वम् यो विपुंसास्त्वविपुंसेषु स्वयध्वम् चतुर्विपुंसा पञ्चविपुंसेषु स्वयध्वम् पञ्चविपुंसाश्चविपुंसेषु स्वयध्वम् षड्विपुंसा सप्तविपुंसेषु स्वयध्वम् सप्तविपुंसा अष्टाविपुंसेषु स्वयध्वम् अष्टाविपुंसा एकान्नविपुंसेषु स्वयध्वम् एकान्नत्रिपुंसास्त्रिपुंसेषु स्वयध्वम् त्रिपुंसा एकत्रिपुंसेषु स्वयध्वम् एकत्रिपुंसा द्वात्रिपुंसेषु स्वयध्वम् द्वात्रिपुंसास्त्रयस्त्रिपुंसेषु स्वयध्वम् देवास्त्रिरेकादशास्त्रित्रयस्त्रिपुंसाः उत्तरे भवत उत्तरवर्तानः उत्तरवर्तानः शक्काम इदम् जुहोमि तन्मे समृच्छताम् प्रयक्तस्यार्पतयोर्हीनाम् ॐ भूर्भुभस्वस्ताः ॐ नमो भगवते रुद्राय त्वमग्ने त्वमग्ने सतर्श्रीयस्ता झट्पटिम् पञ्चाङ्गम् समृत्यपेत्
सद्योदातं प्रपद्यामि सद्योदाता च वै नमो नमः भवे भवे नाति भवे भवस्वहाम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमस्तेष्ठाय नमो रुद्राय नमस्काराय नमःकलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरनरेभ्यः सर्वेभ्य स्वल्प सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशार्सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। ततः साष्टाङ्गनमस्कारः हिरण्यगर्भस्तमवर्तताग्रे भूतस्य जातःपतिरेक आसीत् तदाधारपृथिवीञ्जापुते मां कस्मै देवादहविषा विधेमा पुरसा नमः यप्राणको निमिषतो महित्वै दरिद्रा जातकतो बभूवा यैते अत्यध्वपदश्चतुष्पदः कस्मै देवादहविषा विधेमा शिरसा नमः ब्रह्मजिज्ञानम् पृथकम् पुरस्तात्तिथीपतस्तुरुतो वेन आवः स बुद्ध्या उपमा अस्य विष्टात्ततस्तयो निपसतस्य विवः दृष्ट्या नमः महीर्यो पृथिवीतर इमम् हिज्ञम् न विच्छदा विकृताम् नोपरीबभिः मनसा नमः उपश्वासय पृथिवी पुनत्याम् पुरुत्वा ते मरुताम् तिष्ठितम् जगत् सदम् दुभे सजोरिन्द्रेण देवैर्दूतात्तवीरो अवशेषशत्रूदु पतसा नमः अग्नेन यसुपधाराजे अस्मान् विस्तारिरेव वयुनानि विद्वान् योध्यत्मद्युहुराटमेनो भूदिष्ठा ये नम उद्यम् विधेम पद्भ्याम् नमः याते अग्ने रुद्रजातनोत्तजातत्वा हि तस्यास्ते स्वाहा जाते अग्नेयाशजा रजाशजा हराशजा तनूरुपदिशिष्टा गत्वरेष्ठसंवतो अपावधि रेसंवतो अपावधि स्वाहा तराभ्याम् नमः किमञ्जमप्रस्तरमाहिषीदाङ्गिरोभिः ऋतुभिस्संविधानः आत्मापङ्क्राक्षविषस्तावहन् स्वेनाराजनहविषामादयस्वा कर्णाभ्याम् नमः इत्यष्टाङ्गम् प्रणम्या पुरसा शिरसा दृष्ट्या मनसा वचसा तथा वज्राङ्कराभ्याम् कर्णाभ्याम् प्रणामोऽष्टाङ्गमुच्यते अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपिणम् एवम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कचर्णम् नागरिकोपवीतिनम् नागाभरणभूषितम् व्याघ्रजन्मोत्तरीयकम् कमण्डल्वक्षसूत्रधरमभयपदकरम् कमण्डल्वक्षसूत्रधरमभयपदकरम् शूलहस्तम् प्रलूतम् कविलजदादूतिनम् शिखापुत्रोदधारिणम् पृटस्कन्धसमारूढम् उमादेशार्धधारिणम् अवतेनाप्लुतम् वृत्तम् दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तम् सुरासुरनमस्कृतम् नित्यम् च शाश्वतम् शुद्धम् ध्रुवमक्षरमव्ययम् सर्वौजापि रवीशानम् वृत्तम् वै विश्वरूपिणम् एवम् ध्यात्वा
गिरसंयक्ततो यजनमारभे। अथावृत्तस्थानार्चनाभिषेक विधिव्याख्यात्यामः उदित एव तीर्थे स्नात्तो देत्यसुचि प्रयतो ब्रह्मचारी शुक्लवासाः तस्य दक्षिणा प्रत्यक्षेशे तन्मुखम् स्थित्वात्मनि देवताम् स्थापयेत्। प्रजननी ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्योरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे रसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादिश्चोतिष्ठेता, कर्णयोरश्चिरोतिष्ठेता, जलादेर्द्रास्तिष्ठन्तु, मूर्ध्नादिद्यास्तिष्ठन्तु, शिरसिमहादेवस्तिष्ठतु, शिखायाम् वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, वरदश्चूरी तिष्ठतु, पार्श्वयोश्चिवाशङ्करोतिष्ठेता, सर्वतो वाजिस्तिष्ठतु, ततो बहिस्तर्वतो त्रिज्वालामाला परिवृतास्तिष्ठन्तु, सर्वेष्वङ्गेषु सर्वा देवताः यथास्थानम् तिष्ठन्तु, माम् रक्षन्तु, मम यजमान् रक्षन्तु, सर्वान् सपरिवारान् रक्षन्तु। अग्निमे वा तिष्ठतः वाक्हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि वायुग्मे प्राणे स्थितः प्राणो हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि सूर्यो मे चक्षुरिस्थितः चक्षुर्हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि चन्द्रमा मे मनोरिस्थितः मनोहृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रम् हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि आपो मे रेतुरस्थिताः रेतो हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि पृथिवी मे शरीरे स्थिता शरीरम् हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि इन्द्रो मे बले श्रितः बलम् हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्ध्ना हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्यृहृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि आत्माम आत्मनिश्रितः आत्मा हृदये हृदयम्पयी अहमृदे अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराभूतमागात् ईश्वररो रस्तभिर्वावृधानः अन्तस्तिष्ठत्तमृतस्य गोपाः इति यथालिङ्गमङ्गानि संवृत्य अभयङ्गन्धपुष्पाक्षरधूपदीपनैवेद्य साम्बूलैरभ्यर्च आत्मान् प्रत्याराधयेत् आराधितो मनुष्यैस्त्वाम् बुद्धैर्देवासुरादिभिः आराधया विभक्त्या त्वाम् माम् गृहाण महेश्वर आत्मावहन्तु हरयस्तकेतुसश्वेतैरस्यैः सह केतुपद्भिः स्वाताजवैर्बलवद्भिर्मनोजवैराजाहि शीघ्रम् मम हव्यानि सर्वू ईशानमावाहयामि मण्डलान्तर्गतम् किर्मजम् राजमानवपुषम् तिरिस्थितम् चन्दरीजिति वकण्डविग्रहम् किनुदजेन्मुनिहस्तदेविदम् शङ्करस्य चरिताकथामृतम् चन्द्रशेखरगुणानुकीर्तनम् नीलकण्ठतपपादसेवनम् तम् भवन्तु मम जन्मजन्मनि स्वामिन् सर्वजगन्नाथ यावत्पूजावसाधकम् तावत्तम् प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिम् आपाहितो भव स्थापितो भव सम्मुखो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव प्रसीद प्रसीदा शिलासनम् कुरु।
शिवो देवालय प्रोक्तः शिवो देवस्तनादनः यदि ज्ञान निर्माल्यम् सोऽहं भावेन पूजयेत्। ततः सत्योजात विधान पूर्वक ध्यानावासनानि षोडशोपचार पूजां समर्पयति। भवानी शंकराभ्यां नमः सर्वोपचार पूजां समर्पयति। ओम अक्षरकस्य प्रश्नस्य अनुसुच्छन्दः अघोर ऋषि सङ्कर्षणमोक्तिस्वरूपो योऽसावादित्यः परमपुरुषत्रयेषरुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीटकम् श्रीसाम्ब सदाशिवप्रीत्यर्थे रुद्राभिषेचनी विनियोगा नमः शम्भवे च अग्निहोत्रात्मये अङ्गुष्ठाभ्याम् नमः अयो भवे च दर्शपूर्णमासात्मने दर्शनीभ्याम् नमः नमश्चङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः मयस्कराय च त्रिरूढमजुगन्धात्मने अनामिकाभ्याम् नमः नमः शिवाय च ज्योतिष्टोमात्मने कनिष्ठिताभ्याम् नमः नमः शिवतराय च सर्वकृत्वात्मने करदलकरपृष्ठाभ्याम् नमः नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः वयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा नमः शङ्कराय च चातुर्मास्यात्मने शिखायी वसतु मयस्कदाय च निरूढपशुबन्धात्मने कवचाय हुम् नमः शिवाय च ज्योतिष्टोमात्मने नेत्रत्रयाय वौषतु नमः शिवतराय च सर्वकृत्वात्मने अस्त्राय भटु भूर्भुवस्वरो व्यतिदिग्बन्धः ज्ञानम् आपादालरभत्फलान्तभुवन ब्रह्माण्डमाविस्फुरतु ज्योतिष्पादिकलिङ्गमौलिविलसत्पूर्णीन्दुवान्तामृतैः अस्तोकाप्रदमेकमीशमनिशम् रुद्रानुवाकानि जपम् ज्याये दीप्तिरसिद्धते कृपपदम् विप्रोऽभिषिणुते शिवम् ब्रह्माण्डौ व्याप्तदेहा वजिदशमधुजा भासमानाभुजङ्गैः कण्ठीकारास्कपर्दाः कलितशिशिगणाश्चन्द्रकूतन्दकर्ताः यक्षा रुद्राक्षपुंसाः प्रणतभयगदाश्चाम्भवा मूर्तिभेदाः रुद्राश्री रुद्रसूक्तप्रकटित भवानः प्रयच्छम् सुसौख्यम्। ॐ षञ्च मे मयश्च मे पिजञ्च मे नृकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे पश्यश्च मे दिशश्च मे भगश्च मे त्रिविणञ्च मे हन्ता च मे धत्ता च मे क्षेमश्च मे दृतिश्च मे रिष्टञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मार्दञ्च मे ऋतञ्च मे जक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घादित्वञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे सजनञ्च मे सूषाच मे सुदिनञ्च मे। ॐ शान्तिश्चान्तिश्चान्तिः। भवम् देवम् तत्पजामि सर्वम् देवम् तत्पजामि ईशान् देवम् तत्पजामि पशुपतेर्देवम् तत्पजामि रुद्रम् देवम् तत्पजामि उग्रम् देवम् तत्पजामि भीमम् देवम् तत्पजामि महन्तम् देवम् तत्पजामि अवस्त्रेवश्च पत्नीस्तत्पजामि सर्वस्त्रेवश्च पत्नीस्तत्पजामि ईशानश्च देवश्च पत्नीस्तत्पजामि पशुपतेर्देवश्च पत्नीस्तत्पजामि पुत्रस्त्रेवश्च पत्नीस्तत्पजामि उग्रस्त्रेवश्च पत्नीस्तत्पजामि भीमस्त्रेवश्च पत्नीस्तत्पजामि महतोदेवश्च पत्नीस्तत्पजामि। अनेन यथाशक्ति रुद्रगायत्रीम् जपे। ॐ अघोरेभ्यो रघोरेभ्यो घोरघोरदरेभ्यः सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शत्रुधारहे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानामीश्वर सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। अनेन यथा रुद्रगायत्री जपेन भगवान् सर्वात्मकः
సర్వంస్తి సాంబ సదాశివ శ్రీ భవానీ శంకరస్వామి పాదారవిందాపణమస్తు. యస్య సత్యాచరామూర్త్యా అపఃపూజాపిరాది న్యూనం సంపూర్ణతాన్యాతి సద్యోగం వేదభక్షితం మంత్రహీనం క్రియాహీనం శక్తిహీనం మహేశ్వరా యత్పూజితం మజాదేవ పరిపూర్ణం తదస్తు తే. అనేన మహన్యాసపారాజనేన భగవాన్ సర్వాత్మకః సర్వం శ్రీ భవానీ శంకర పాదారవిందార్పణమస్తు. ఆత్మా గిరిజామలి పరిజనా ప్రాణాత్రీరం గృహం పూజాకే విషయోపభోగరచనా నిద్రా సమాధిస్థితి సంచాస్పదయో ప్రదక్షిణ విధి స్తోత్రాది సర్వాదిలో యత్యకర్మ కరోతి తత్తదగినం భూతమారాధన శంభో తవారాధనం కరచరణ కృతం వా కర్మ వాగ్రాజజం వా శ్రవణజనజం వా మానసం వాపరాధం విహితమవిహితం వా సర్వమే దక్షమస్వా శివశివకరుణార్చే మహాదేవ శంభో మహాదేవ శంభో. సహనాభవతు సహనూపునస్సు సహ వీర్యంకరవావహై తేజస్వినావీతమస్సు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి.